ब्रह्मस्त्रीश हरस्वरूपमचलं लिङ्गं जगद्व्यापकं सत्त्वज्ञानमनन्तमक्षरमजं चान्तर्बहिर्व्यापकं स्वच्छन्दं सुगुणाश्रितं सदमलं सर्वेश्वरं शाश्वतं वन्देहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम्

उत्पत्तिस्थितिनाशनं जगदिदं चैतन्यबीजात्मकं वन्देहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरं शास्त्राकारमनेककाव्यरचना का दीक्षोपमाङ्गीकृतं कालातीतमनादिसिद्धा परमं कर्पूरगौरोपमम् निस्सीमं निगमादितं निधिपरं नेतीतिनिद्धारितं वन्देहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् भूतानामधिदैवतं निजमहातत्त्वं पुराणं परं मूलास्थाननिवासिनं मुनिवरं मृत्युञ्जयं मुक्तिदं सर्वोपाधिविवर्जितं च विषयैः सर्वेन्द्रियैः स्वादितं वन्देहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् आदिव्याधिहरं दृणामतिशयं चारोग्यमायुःकरं सौभाग्यं सकलेप्सितार्दकरणं सम्पत्करं शोभनं कल्याणं कलिदुःखदोषशमनं कारुण्यपुण्येश्वरम् वन्देहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरम् आनन्दानन्दकर्ता त्रिभुवनगुरु शुद्धसत्त्वप्रधानम् अज्ञानं ज्ञानदाता गणयति शयनं शुद्धसत्त्वप्रकाशम् सोऽहं सर्वात्मत्वे जगदकिलपदं पूर्णबोधं पुराणं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरं भक्तानामभयङ्करं भवभयक्लेशापहारं शुभं निर्विघ्नं निरुपद्रवं सुनियतं नित्योत्सवं निर्मलम् शत्रुस्तामसहारिणं लघुनतापत्रयोन्मूलनं वन्देऽहं गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरं सोऽहं हंसः स्वगतवरपरं पूर्णमानन्दसाक्षी व्योमाकारं विशालं विभवप्रभवभूतमाजन्तसाक्षी ज्ञानं ज्ञानाद्धसारम् अहमिह नियतम् अद्वितीयं वन्देऽहङ्गुरुपूर्णबोधमनिशं श्रीदत्तयोगीश्वरं श्रीदत्तयोगीश्वरं श्रीदत्तयोगीश्वरम्